costume, very fun. भगिनी कं कथां वदतु। अस्तु, अद्य अहं गणेशस्य एकां कथां श्रावयामि। एकवारं कुबेरः गणेशं भोजनार्थम् आहूतवान्। कुबेरः कः भगिनी? धनस्य अधिपतिः भवति कुबेरः। सः कुबेरः गणेशं भोजनार्थम् आहूतवान्। गणेशाय भोजनं बहु रोचते। सः अस्तु अहम् आगमिष्यामि इति उक्तवान्। तदा मूषकस्य उपरि उपविश्य गतवान् गणेशः। गत्वा तत्र लड्डुकं, पायसम्, अन्नं, क्वथितं बहु किमपि निर्मितवन्तः आसन्। सर्वं खादितवान् गणेशः। उदरं पूर्णं जातं। तदा चलितुमेव न शक्तवान्। पुनः मूषकस्य उपरि उपविश्य गृहम् आगच्छन् आसीत्। गणेशस्य गृहं कुत्र भवति? कैलासपर्वतं प्रति आगच्छन् आसीत्। आगमनवेलायां मार्गे एकः सर्पः आगतः। सर्पः कथं करोति? बुश् इति कृतवान्। तदा मूषकः सर्पं दृष्ट्वा भीतिं प्राप्तवान्। कम्पनं जातं मूषकस्य। तदा मूषकः पतितवान् भीत्या। तदा मूषकस्य उपरि तु गणेशः उपविष्टवान् आसीत्। सः अपि पतितवान्। तं गणेशं दृष्ट्वा चन्द्रः हसितवान्। कथं हसितवान्? हसितवान्। तदा गणेशस्य कोपः आगतः। मां दृष्ट्वा हसति, मम उपहासं करोति, तिष्ठतु, शापं ददामि इति उक्त्वा भवान् कृष्णः भवतु, भवन्तं कोऽपि न पश्यति इति शापं दत्तवान्। तदा चन्द्रस्य भीतिः, मास्तु, कृपया शापं मा ददातु, कृपया मयि दयां करोतु इति प्रार्थनां कृतवान्। तदा गणेशः, अस्तु, इतः परम् उपहासं मा करोतु, क्षमां ददामि इति उक्तवान्। उक्त्वा भवान् यावता पूर्णचन्द्रः न भवति तावता प्रतिदिनं भवतः आकारः परिवर्तितः भवति। वदति, अस्तु, धन्यवादः, इतः परं कस्यापि उपहासं न करोमि, कमपि दृष्ट्वा न हसामि, क्षम्यताम् इति क्षमायाचनाम् अपि कृतवान्। तदा गणेशः सर्वं भोजनम् उदरे पूरयित्वा सर्पमपि उदरे बद्ध्वा कैलासपर्वतं प्रति सुखेन गतवान्। अतः जीवने कस्यापि उपहासः न कर्तव्यः। कस्यापि उपहासः न कर्तव्यः। दिने अपरां कथां श्रावयतु। पुनः मिलामः। धन्यवादः।